रामायणं रामप्राप्तिपूर्वकम् अयनं मार्गः यस्मिन् तत् रामायणं। रामଙ୍କ ପ୍ରାପ୍ତି ପୂର୍ବକ ଯେଉଁ ମାର୍ଗ ରହିଛି ତାହା ହେଉଛି ରାମାୟଣ ଅଥବା ରାମस्य ଚରିତାନ୍ୱିତम् ଅୟनं ଶାସ୍ତ୍ରମ୍ यस्मिन् तत् ରାମାୟଣମ୍। ରାମଙ୍କ ଚରିତ ଯେଉଁଠାରେ ବର୍ଣ୍ଣିତ ତାହା ହେଉଛି ରାମାୟଣ। महर्षि वाल्मीकि नाम रामायणं विरचितम्। रामायण चरित विषय रे महर्षि वाल्मीकि रचना करछन्ति। वाल्मीकिଙ୍କ अन्य नाम रत्नाकर अटे। वाल्मीकेः पूर्व नाम रत्नाकरः आसीत्। चैत्रपक्षे शुक्लनवम्यां तिथ्यौ इक्ष्वाकुवंशे रामचन्द्रः अजायत। रामायणे अनुष्टुप्छन्दः, करुणरसः, माधुर्यगुणः, भारतीवृत्तिः, पाञ्चालीरीतिश्च प्रधानभूतः भवति। चैत्रपक्ष शुक्ल नवमी तिथिरे आमे रामंकर जन्मदिवस पालन करूँ। से विषय एठारे वर्णना कराଯାଇଛି जे चैत्रपक्ष शुक्ल नवम्यां तिथौ इक्ष्वाकुवंशे रामचंद्र जन्मग्रहण करथिले। रामायणे अनुष्टुप्छन्दः, करुणरसः, माधुर्यगुणः, भारतीवृत्तिः, पाञ्चालीरीतिः प्रधानभूतः भवति। अत्र सप्तकाण्डानि सन्ति। एठारे मुख्यतः 7टी काण्ड विषय वर्णना कराଯାଇଛି। संपूर्ण रामायण को 7टी काण्डरे विभक्त कराଯାଇଛି एवं 500 सर्ग एवं 24,000 श्लोकरे रामायण वर्णित अटे। यथा 7टी काण्ड बालकाण्ड, अयोध्याकाण्ड, अरण्यकाण्ड, किष्किन्धाकाण्ड, सुन्दरकाण्ड, युद्धकाण्ड, उत्तरकाण्ड एभली भावरे 7टी काण्ड रचित होइछि। रामायणे सप्तकाण्डानि सन्ति यथा बालकाण्ड 77 सर्ग, अयोध्याकाण्ड 119 सर्ग, अरण्यकाण्ड 75 सर्ग, किष्किन्धाकाण्ड 67 सर्ग, सुन्दरकाण्ड 68 सर्ग, युद्धकाण्ड 128 सर्ग, उत्तरकाण्ड 111 सर्ग रहिछि। तेषु काण्डेषु आदिमकाण्ड, बालकाण्डम्, अन्तिमकाण्डम्, उत्तरकाण्डम् इति प्रथमकाण्ड भावरे बालकाण्ड सुपरिचित अटे एवं अन्तिमकाण्ड भावरे उत्तरकाण्ड सुपरिचित अटे। रामायणे युद्धकाण्डः सर्वबृहत् अटे। सर्वलघुकाण्ड किष्किन्धाकाण्ड अटे। अस्मिन् रामायणे केतेकଙ୍କ मतरे 645 सर्ग एवं केतेकଙ୍କ मतरे 500टी, मुख्यतः 500 सर्ग बोली कहा जाए। अतः 24 सहस्रे रामायणम् इति उच्यते। एवं क्रमेण रामायणे बाल, अयोध्या, अरण्य, किष्किन्धा, सुन्दर, युद्ध, उत्तरकाण्डानि इति। तपः सध्याय निरतं तपस्वी वाग्मिदाम्बरं नारदं परिप्रपश्य वाल्मीकिमुनिपुङ्गवम्।